आरम्भं कुर्मः वा? भवतु। वयं पठितवन्तः लिखितवन्तः अपि कविसमयस्य प्रसिद्धस्थानानि एतानि सन्ति साहित्यदर्पणे उक्तानि। इतोपि किञ्चित् अस्माभिः पठनीयमस्ति। तत्पूर्वं यत्पूर्वं पठितं तदेकवारं पठामः श्लोकान्। मिलित्वा पठितुं शक्यते वा इति प्रयासं कुर्मः। यदि मध्ये दोषः भवति अहं स्थगयतु इति वदामि। आरम्भे अहम् आरम्भं करोमि, अनन्तरं तदुक्त्वा एव भवद्भिः आरम्भः करणीयः। मालिन्यं व्योम्नि पापे अन्ते किमस्ति? इत्याद्युन्नेयमन्यत् प्रबन्धे इति एतावत् साहित्यदर्पणे उक्तम्। प्रमुखस्थानानि एतानि एव। अन्यानि कानिचन स्थानानि अपि उक्तानि। अन्यानि अपि कविसमयस्थानानि कानिचन प्रसिद्धानि उक्तानि। काव्यमीमांसायां तु बहु विस्तरेण उक्तं, तावत् अस्माभिः अधुना पठितुं न शक्यते। अतः पूर्वमपि आचार्यैः उक्तं किञ्चित् केवल वृक्षाणां विषये, वृक्षेषु पुष्पविकासः कथं भवति इति। वृक्षः स्त्रियः च सर्वत्र भवन्ति, परन्तु भिन्न भिन्न वृक्षेषु स्त्रियः किं कुर्वन्ति चेत् पुष्पं विकसति इति एकं पद्यमस्ति। अत्र अस्ति, पश्यतु। अहं पाठयामि, अनुवदतु। स्त्रीणां स्पर्शात् प्रियङ्गुः विकसति बकुलः सीधुगण्डूषसेकात् पादाघातादशोकः तिलककुरबकौ वीक्षणालिङ्गनाभ्यां मंदारो नर्मवाक्यात् पटुमधुहसनात् चंपको वक्त्रवातात् चूतो गीतान्नमेरुः विकसति च पुरो नर्तनात् कर्णिकारः। एकैक पुष्पस्य अत्र एकैकं कारणं विकासस्य। किं? स्त्रीणां स्पर्शात् प्रियङ्गुः। सर्वत्र कः वृक्षः इति बहु न चिन्तनीयम्। अत्र नामानि सन्ति, काव्येषु अपि तथा वर्णनम् आगच्छति। अतः स्त्रीणां स्पर्शात् प्रियङ्गुः, प्रियङ्गुः स्त्रीणां स्पर्शात् विकसति। बकुलः सीधुगण्डूषसेकात्। सीधु इत्युक्ते मद्यं, सीधुपानम् इत्युक्ते मद्यपानं। पूर्वमपि उक्तमत्र खलु। किमिति? पादाघातादशोकं विकसति बकुलं योषितामास्यमद्यैः इति। तदेव बकुलः सीधुगण्डूषसेकात् विकसति। एवं पादाघातादशोकः, तदपि पूर्वमेव उक्तम्। अत्र लेखने दोषः जातः अस्ति, अशोकः इति भवेत्, सकारः आगतः अस्ति।
तिलककुरबकौ वीक्षणालिङ्गनाभ्याम्। अत्र यथासङ्ख्यम् अन्वयः। वीक्षणेन किं पुष्पं? तिलकपुष्पम्। आलिङ्गनेन कुरबकपुष्पम् इति। मन्दारो नर्मवाक्यात्, नर्मवाक्यात् मन्दारः, मन्दारपुष्पम्। अत्र सर्वं तरुः इति कारणेन पुंलिङ्गे दत्तवन्तः। तरुः अपि विकसति इत्युक्ते तरौ पुष्पं विकसति इत्येव अर्थः। मन्दारो नर्मवाक्यात् पटुमधुहसनात् चम्पकः, चम्पकः पटुमधुहसनात् इति हासेन इति। वक्त्रवातात् च्यूतः, वक्त्रवातात् मुखस्य वायुना च्यूतः। गीतात् नमेरुः, नमेरुवृक्षः इति अस्ति, सः गीतात्। पुरोनर्तनात् कर्णिकारः, कर्णिकारः इति यः वृक्षः अस्ति अथवा यत् पुष्पम् अस्ति तद् पुरोनर्तनात् विकसति इति। तर्हि एकवारं गणयामः कति पुष्पाणां विषये उक्तं। स्त्रीणां स्पर्शात् प्रियङ्गुः एकं, सीदुगण्डूषशेकात् बकुलः, पादाघातात् अशोकः, तिलकः कुरबकः, मन्दारः, चम्पकः, च्यूतः, नमेरुः, कर्णिकारः इति एकादशानां वृक्षाणां कृते एकादश क्रियाः वर्णिताः। तर्हि कस्य वृक्षस्य काः क्रियाः? इदानीम् एकादश भवेत्, सर्वत्रापि क्रियापदं स्यात्। उदाहरणार्थं स्त्रीणां स्पर्शात् प्रियङ्गुः विकसति। स्त्रीणामिति सर्वत्र अन्वयः। अत्र पुंलिङ्गे दत्तमस्ति प्रियङ्गुवृक्षः विकसति, तस्य तात्पर्यं तु प्रियङ्गुपुष्पम् इत्येव। अतः वयम् अत्र यथा अस्ति तथैव लिखामः। स्त्रीणां स्पर्शात् प्रियङ्गुः विकसति, स्पष्टमस्ति, पुनः अत्र दोषः न भवेत्। द्वितीयं कथं? स्त्रीणां सीदुगण्डूषशेकात् बकुलः विकसति। एतादृशवाक्यमेव लेखनीयम्। इदानीं कुत्रापि दोषः न स्यात्। तत्र कुत्रचित् क्रियापदानां भेदः सर्वम् आसीत्, अत्र कोऽपि भेदः नास्ति, सर्वं समानम् अस्ति। अतः विना दोषम् इदानीं लेखनीयं भवद्भिः। एकादश वाक्यानि भवेयुः। तत्र यत्र द्विवचनमस्ति तद् एकवचनरूपेण परिवर्तनीयम्।
अस्तु अत्र यथा एक्स्प्रेस् यानं गच्छति तदा गच्छेत् मध्ये मध्ये स्थगनं दोषः सर्वं न भवेत् स्त्रीणां स्पर्शात् प्रियङ्गुवृक्षः विकसति हा स्त्रीणां मध्यनिष्ठीवनात् बकुलः विकसति हा स्त्रीणां पादाघातात् अशोकवृक्षः विकसति स्त्रीणां वीक्षणेन तिलकवृक्षः विकसति स्त्रीणाम् आलिङ्गनेन कुरबकवृक्षः विकसति स्त्रीणां मधुरवाक्यात् मन्दारवृक्षः विकसति स्त्रीणां मन्दहासात् चम्पकः विकसति स्त्रीणां मुखानिलात् चूतः विकसति स्त्रीणां मधुरगीतात् नमेरुवृक्षः विकसति स्त्रीणां नृत्यात् कर्णिकारवृक्षः च विकसति अन्ये एवमेव स्त्रीणां स्पर्शात् प्रियङ्गुः विकसति स्त्रीणां सीधुगण्डूषसेकात् बकुलः विकसति स्त्रीणां पादाघातात् अशोकः विकसति स्त्रीणां वीक्षणात् तिलकः विकसति स्त्रीणाम् आलिङ्गनेन कुरबकः विकसति स्त्रीणां नर्मवाक्यात् मन्दारः विकसति स्त्रीणां पटुमधुरहसनात् चम्पकः विकसति स्त्रीणां वक्त्रवाकात् चूतः विकसति स्त्रीणां गीतात् नमेरुवृक्षः विकसति स्त्रीणां नर्तनात् कर्णिकारः विकसति। उत्तमम् बालकाः न सन्ति वा अस्तु भवान् मास्तु अन्ये पश्यतु एवं वेगेन पठनेन मध्ये लघुदोषः भवति चेत् न ज्ञायते उत्तमम् इत्येव वदामः यथा यानचालनसमये मध्ये लघुगर्तः भवति चेत् न ज्ञायते वेगेन चालयामः चेत् महागर्तः भवति चेदेव पतामः अतः लघुलघुदोषाः सन्ति चेत् चिन्ता मास्तु धैर्येण पठन्तु सा श्रीजा तदा एव सिद्धा आसीत् पठतु स्त्रीणां स्पर्शात् प्रियङ्गुः विकसति स्त्रीणां सीधुगण्डूकसेकात् बकुलः विकसति स्त्रीणां पादाघातात् अशोकः विकसति स्त्रीणां वीक्षणात् तिलकः विकसति स्त्रीणाम् आलिङ्गनेन कुरबकः विकसति स्त्रीणां नर्मवाक्यात् मन्दारः विकसति स्त्रीणां पटुमधुरहसनात् चम्पकः विकसति स्त्रीणां वक्रवातात् च्यूतः विकसति स्त्रीणां गीतात् नमेरुः विकसति स्त्रीणां नर्तनात् कर्णिकारः विकसति सम्यक् पठनीयं वा पूजया स्त्रीणां स्पर्शात् प्रियङ्गुः विकसति स्त्रीणां सीघुगण्डूषेकात् बकुलः विकसति स्त्रीणां पादाघातात् अशोकः विकसति स्त्रीणां वीक्षणेन तिलकः विकसति स्त्रीणाम् आलिङ्गनात् कुरबकः विकसति स्त्रीणां नर्मवाक्यात् मन्दारः विकसति स्त्रीणां पठुमधुरहसात् चम्पकः विकसति स्त्रीणां वक्रवातात् चूतः विकसति स्त्रीणां गीतात् नमेरुः विकसति स्त्रीणां नर्तनात् कर्णिकारः विकसति। उत्तमम् बालकेषु एकः वदति चेत् अग्रे गच्छामः नो चेत् एतदेव पुनः पुनः शृणुमः बालिकानां मुखतः राहुलः मास्तु अन्ये सोमप्रकाशः अद्य किमपि न उक्तवान् वदतु बालकाः केऽपि न पठन्ति चेत् मया एव पठनीयं भवति पुनः यतोहि नो चेत् अग्रे न गच्छामि इति उक्तवान् अस्मि राहुलस्य पार्श्वे अस्ति खलु पठतु स्त्रीणां स्पर्शात् प्रियङ्गुः विकसति स्त्रीणां सीधुगण्डूत्
बकुलः विकसति, स्त्रीणां पादाघातेन अशोकः विकसति, स्त्रीणाम् आलिङ्गनेन कुरबकः विकसति, स्त्रीणां वीक्षात् तिलकः विकसति, स्त्रीणां वीक्षणात् स्त्रीणां आलिङ्गनात् स्त्रीणाम् आलिङ्गनात् मन्दारः विकसति। कुरबकः तत्र किमस्ति तिलककुरबकौ वीक्षणालिङ्गनाभ्याम् इति अस्ति। तिलकः वीक्षणात् कुरबकः आलिङ्गनात् इत्यर्थः। मन्दारस्य वदतु। ओ इदानीं सर्वम् इतस्ततः जातं वा? भवतु। अन्यस्य कस्यापि बालकस्य इच्छा अस्ति वा वक्तुं? भवतु, वयम् अग्रे गच्छामः। इदानीम् उदाहरणानि पश्यामः। मालिन्यं कुत्र कुत्र उक्तमस्ति? आरम्भे एव व्योम्नि पापे च। पापे कथं मालिन्यम् इति एकं श्लोकं पश्यामः। अर्धं श्लोकं किमस्ति अत्र? कलङ्कमालिन्यमिषेण चन्द्रमा दधात्ययम् पान्थवधू वधो वधोद्भवम् इति। बहूनि काव्यानि यदा पठामः तदा ज्ञायते। पान्थवधूः इत्युक्ते का? यस्याः प्रियकरः दूरदेशं गतवान् भवति, पान्थः भवति, तस्य पत्नी सा विरहेण रोदनं कुर्वती भवति। सर्वकाव्येषु एतद् वर्णितमस्ति। गाथा सप्तशती इत्यादिषु एकं वर्णनमस्ति। प्रियकरः दूरदेशं गतवान्, कदा आगच्छामि इति उक्तवान् अस्ति सः। 30 दिनानन्तरम् आगमिष्यामि इति। एतस्याः दिनगणना करणीया खलु। तदानीं तु दिनाङ्कः क्यालेण्डर् सर्वं नासीत्। अतः किं करोति स्म? दिनगणनार्थं भित्तौ एकां रेखां स्थापयति स्म। एकं दिनं, दिनद्वयम् इति एवम् अभवत् इति। तस्याः गृहं सम्यक् नास्ति। अतः यदा वृष्टिः भवति अन्तः जलं प्रविशति। यदा अन्तः जलं प्रविशति भित्तौ लिखितचिह्नं दिनगणनार्थं किं भवति? नष्टं भवति। तदनन्तरं न दृश्यते। तद् न गच्छेत् इति यदा वृष्टिः आगच्छति तद् रक्षति स्म, सा आच्छादनं करोति स्म। अनन्तरं गृहस्य वस्तूनि गच्छन्ति चेत् गच्छन्, चिन्ता नास्ति। तथा क्लेशः खेदः भवति प्रियं विना पान्थवधूनां। कदाचित् मरणमपि प्राप्नुवन्ति इति वर्णयन्ति। यदि चन्द्रः आगच्छति विरहः इतोपि अधिकः भवति चन्द्रं दृष्ट्वा इति। अतः यदि मरणं भवति तादृश पान्थवधूजनस्य, तर्हि तत्र कारणं कः? कः कारणं? विरहः कारणं। विरहं कः किम् इतोपि अधिकं करोति? चन्द्रः विरहं वर्धयति। अतः यदि मरणं भवति कारणं कः? चन्द्रः इति वक्तुं शक्यते। अतः तत्र एकस्य मारणं तु पापाय एव खलु। अत्र पुनः किमपि कविसमयः सर्वं द्रष्टव्यं नास्ति, सामान्यज्ञानम् एतत्। पश्यतु, कलङ्कमालिन्यमिषेण चन्द्रमाः दधात्ययं दधात्यघं पान्थवधू वधोद्भवम्। पान्थवधू वधोद्भवम् अघम्। अघः नाम पापम् इत्यर्थः। चन्द्रमाः पापं धरति। पापम् इत्यस्य रूपं नास्ति, तर्हि पापस्य वर्णः कः? मालिन्यं। पापम् इत्युक्ते मालिन्यम् इति उक्तमस्ति। तद् मालिन्यम् एव चन्द्रे अस्ति खलु कलङ्करूपेण। तद् वदति कलङ्कमालिन्यमिषेण चन्द्रमाः। कलङ्कं केन? मिषेण। मिषेण इत्युक्ते व्याजेन इति अर्थः। एवं वयं वस्तुतः गृहकार्यं न कृतवन्तः भवामः, तथापि पुस्तकं गृहे स्थापितवान् अस्मि इति वदामः। तद् मिष अथवा व्याजः इत्युच्यते। अत्र प्रस्तुति अकरणे व्याजः स, कारणं न। कारणं वास्तविकं भवति। एवं कलङ्कं धरति, वस्तुतः कलङ्कं न तद्। किमिति कविः वदति? मालिन्यं। मालिन्यं किमर्थम् आगतं? पापं। पापं किमर्थं चन्द्रस्य? पान्थवधू वधस्य कारणात्
पापमस्ति, पापं तदेव मालिन्यरूपेण तत्र आकाशे भाति इति वर्णितमस्ति। अत्र तर्हि कविसमयः कः अस्ति? मालिन्यं व्योम्नि, व्योम्नि पापे, मालिन्यं पापे इति इत्यस्य उदाहरणं। सर्वस्यापि उदाहरणमेवं सरलतया न लभ्यते, अतः यद् लब्धं तदहं कतिचन एव उदाहरणानि सङ्गृहीतवान्, तत्र एकम्। अनन्तरं धवलता, धवलता कुत्र वर्णिता? यशसि, हासे, कीर्त्यां। पश्यामः यशसि वा, यशसि कथं धवलता अस्ति इत्यत्र। यथा यथा भोजयशो विवर्धते सितां त्रिलोकीमिव कर्तुमुद्यतं तथा तथा मे हृदयं विदूयते प्रियालकाली धवलत्वशङ्कया। एकवारं पठामः वा? अहं पाठयामि, अनुवदतु। यथा यथा भोजयशो विवर्धते सितां त्रिलोकीमिव कर्तुमुद्यतं तथा तथा मे हृदयं विदूयते प्रियालकाली धवलत्वशङ्कया। सर्वाणि पदानि सुपरिचितानि एव सन्ति। भोजप्रबन्धः इति कश्चन ग्रन्थः अस्ति। तत्र भोजस्य वर्णनं बहु भवति, अन्यदपि बहु वर्णनं भवति। तद् वयं पठितुं शक्नुमः। तत्र उत्तमश्लोकान् यः रचयति तस्मै भोजराजः बहु धनं यच्छति स्म इत्यपि वर्णनम् अस्ति। अतः भोजराजस्य वर्णने बहवः उद्यताः। एकः एवं कविसमयम् आश्रित्य, यशसः वर्णः कः? धवलवर्णः। अतः भवतः यशः वर्धते इति अहं खिन्नः अस्मि इति वदति। केवलम् एवमेव वदति चेत् तं कारागारे स्थापयेत् भोजराजः। यशः वर्धते चेत् किमर्थं खिन्नः इति तस्य कारणमपि वदति बहु सुन्दरतया। यथा यथा भोजयशो विवर्धते सीतां त्रिलोकीमिव कर्तुम् उद्यतं। त्रिलोकी इत्युक्ते त्रयाणां लोकानां समाहारः। त्रिलोके विद्यमानानि सर्वाणि अपि वस्तूनि श्वेतरूपेण परिवर्तमानानि सन्ति। कारणं किम्? भवतः यशः। यशसः वर्धनं यदा जायते श्वेतवर्णस्य वर्धनं जायते। यत्र कुत्रापि पश्यति चेदपि श्वेतवर्णः एव। सीताम् इति उक्तं। सीताम् इत्युक्ते श्वेतवर्णं। त्रिलोकीं सीताम् इव कर्तुम् उद्यतं यशः यद् विवर्धते तथा तथा मे हृदयं विदूयते। विदूयते नाम खेदः भवति। किमर्थं खेदः? प्रियालकाली धवलत्वशङ्कया। प्रियायाः अलकाः। अलकाः इत्यस्य अर्थः कः? न अलकाः केशाः, केशस्य पुरोविद्यमानाः केशाः अलकाः। अलकाः केशाः कदा श्वेतवर्णतां गच्छन्ति? वस्तुतः वार्धक्ये, यदा सौन्दर्यं नश्यति तदा। एवं भवतः यशः कारणतः सर्वत्र श्वेतवर्णः वर्धमानः अस्ति। इतोपि यशः वर्धते चेत् मम प्रियायाः अपि केशः श्वेतवर्णीयाः भवन्ति। केशाः, सा वृद्धा भविष्यति इति कारणतः अहं दुःखम् अनुभवामि इति कविसमयाधारेण वर्णयति। अत्र कः कविसमयः अस्ति? यशसि अथवा कीर्तौ धावल्यम् अस्ति इति एकः कविसमयः अत्र अस्ति। तेन भोजराजस्य वर्णनं प्रस्तुतम् अस्ति। अन्यः एकः तदा वदति, एतमेव कविसमयम् आश्रित्य, महाराज श्रीमन् जगति यशसा ते धवलिते पयः पारावारं परमपुरुषोऽयं मृगयते कपर्दी कैलासं करिवरमभौमं कुलिशभृत् कलानाथं राहुः कमलभवनो हंसमधुना। कः किं किम् अन्विष्यति इति एकवारं पठामः। महाराज श्रीमन् जगति यशसा ते धवलिते पयः पारावारं परमपुरुषोऽयं मृगयते कपर्दी कैलासं करिवरमभौमं कुलिशभृत्
कलानाथं राहुः कमलभवनो हंसमधुना। शिखरिणी, शिखरिणी वा? हा। यथा यशः वृद्धं कस्य? भोजराजस्य। त्रिलोक्याम् अपि तदानीं क्लेशः जनानामेव न देवानामपि अभवत्। किमर्थं? श्वेतवर्णः यदा अधिकः भवति, श्वेतवर्णीयं वस्तु अस्ति चेत् तद् नष्टं भवति, तद् शीघ्रं न लभ्यते। तदेव खलु यानेन गमनसमये कृष्णवर्णीयधेनुः रात्रौ तत्र शयनं करोति चेत् मार्गे वयं द्रष्टुं न शक्नुमः, यतोहि कृष्णवर्णः अन्धकारः अपि, धेनुः अपि कृष्णवर्णीयः इति। एवं सः वदति महाराजश्रीमन् एतद्वयमपि सम्बोधनं। जगति यशसा ते धवलिते, जगति धवलिते, जगत् धवलितं कृतवान् भवान्, सर्वम् इदानीं श्वेतवर्णीयं। किं कारणतः श्वेतवर्णीयं? यशः कारणतः। पयः पारावारं परमपुरुषोऽयं मृगयते, मृगयते अन्विष्यति इत्यर्थः। किम् अन्विष्यति? पयः पारावारं। पारावारः, पारावारः कः? समुद्रोऽब्धिरकोपारः पारावारः समुद्रः। पयः पारावारः नाम क्षीरसागरः। क्षीरसागरस्य कः वर्णः? श्वेतवर्णः। पश्यतु, भोजस्य यशसः कारणतः सर्वाणि वस्तूनि श्वेतानि, अतः क्षीरसागरं कुत्र? तन्मध्ये श्वेतवस्तुषु इति। कः? परमपुरुषः। परमपुरुषः कः? विष्णुः। विष्णुः अन्विष्यति इति। कपर्दी, कपर्दी शिवः। सः किम् अन्विषति? कैलासम् अन्विष्यति। कैलासोऽपि न दृश्यते। किमर्थं? किमर्थं कैलासः न दृश्यते? धवलत्वम् अस्ति। इदानीं धवलवर्णीयवस्तूनि कानि अपि सरलतया अन्वेष्टुं न शक्यानि, यतोहि सर्वमपि धवलमस्ति इति कारणतः। एवं पयः पारावारं परमपुरुषोऽयं मृगयते, कपर्दी कैलासं मृगयते इत्यत्र अन्वयः। करिवरम् अभौमं कुलिशभृत्। कुलिशभृत् कः? कुलिशं नाम किम्? कुलिशं वज्रं, वज्रायुधः। इन्द्रः न, कुलिशम् इत्युक्ते कुलिशभृत् इन्द्र। इन्द्रः किम् अन्विषति? करिवरम् अभौमम्। तस्य ऐरावतः अपि श्वेतवर्णीयः खलु। तम् इदानीं पश्यतु, महावस्तूनि यानि सन्ति श्वेतवर्णीयानि, सागरः, पर्वतः, गजः, क्षीरसागरः तदेव, समुद्रः न दृश्यते इति। एवं कलशभृत् तदन्विष्यति। कलानाथं राहुः, चन्द्रं राहुः। चन्द्रः अपि श्वेतवर्णीयः। किमर्थं राहुः चन्द्रम् अन्विषति? ग्रहणाय। चन्द्रस्य विषये कोपः अस्ति खलु तस्य, अतः ग्रहणाय चन्द्रम् अन्विषति। पुनः कमलभवनो हंसमधुना। ब्रह्मणः वाहनं हंसः, अतः तम् अन्विषति। कः? ब्रह्मा। एवं कमलभवनः हंसम् अन्विषति। अत्र कः कविसमयः उपयुक्तः? यशसः धवलता। यशसः धवलता इत्यस्य बहूनि उदाहरणानि अन्यत्र अन्यत्र लभ्यन्ते, अतः एकम् उदाहरणद्वयम् अत्र अहं प्रस्तुतवान्। एकवारं भवन्तः एव स्वयं पठन्तु, अहम् आरम्भं करोमि तदनन्तरं। महाराज श्रीमन् एवम् अर्थम् अनुसन्धाय द्वित्रवारं पठन्ति चेत् कण्ठस्थमपि भवति। भवतु, अग्रे गच्छामः। अत्र चम्पूरामायणस्य पद्यं पापम् अस्ति। पापस्य वर्णः कः? पापस्य कृष्ण अथवा अयशसः कृष्णवर्णः। यशसः श्वेतवर्णः चेत्
अयशसः कृष्णवर्णः रावणस्य हृदये अयशः सर्वमासीत् इति रजनिचरमभागे अहं पाठयामि अनुवदन्तु रजनिचरमभागे वारसीमन्तिनीनां करतलकलिताभिर्दीपिकामार्जनीभिः दिशि दिशि परिमृष्टं यत्तमस्तत्समस्तम् हृदयमवजगाहे केवलं रावणस्य चम्पूरामायणस्य पद्यं कः लिखितवान् चम्पूरामायणं भोजराजः लिखितवान् यदा सीता रावणस्य कुत्र भवति अशोकवने भवति तदानीं हनुमान् तत्र गच्छति रावणः सीतां द्रष्टुम् आगच्छति रावणस्य आगमनात् प्राग् रात्रौ खलु आगच्छति अतः दीपं ज्वालयन्त्यः काश्चन सेविकाः अपि आगच्छन्ति ताः यदा दीपं ज्वालितवत्यः कस्य नाशः जातः दीपकारणतः अन्धकारः विनष्टः विनष्टः इत्युक्ते कुत्रापि गच्छेत् खलु सः अन्धकारः कृष्णवर्णः अत्र इदानीं किमपि वस्तु अस्ति अत्र नास्ति इत्युक्ते अन्यत्र स्यात् तथैव इदानीम् अन्धकारः कुत्र अस्ति इति कविः वर्णयति यत् तमः तत्समस्तं हृदयम् अवजगाहे हृदयम् एव प्रविष्टं कस्य रावणस्य केवलं रावणस्य हृदयं प्रविष्टम् अतः अयशः एव एवं परदारापहरणम् इत्युक्ते अयशः यशः न तद् यशसः श्वेतवर्णः चेत् अयशः अयशसः कृष्णवर्णता इति तु प्रसिद्धमेव अतः एतदुक्तं तदपि दिशि दिशि परिमृष्टम् इति उक्तं दीपिका मार्जनीभिः मार्जनीं स्वीकृत्य यदा सम्मार्जनं कुर्मः प्रतिदिनं तदानीम् इतस्ततः तद् धावयामः अवकरम् एवं दिशि दिशि परिमृष्टं किं तमः अन्धकारः कुत्र गतं रावणस्य हृदयमेव प्रविष्टम् इति वर्णनमस्ति अत्र अयशसः कृष्णवर्णता इति कविसमयः आश्रितः ज्ञातं खलु एकवारं श्लोकं पठन्तु भवन्तः रजनिचरमभागे ज्ञातम् अत्र कः कविसमयः प्रयुक्तः अयशसः कृष्णवर्णत्वं सम्पूर्णं वक्तव्यं नो चेत् अत्रापि अयशसः कृष्णवर्णत्वम् इत्यस्य एकम् उदाहरणं नैषधीयचरितात् एतद् पाठयामि अनुवदन्तु स्फुरद्धनुः निस्वनतद्घनाशुग प्रगल्भवृष्टिव्ययितस्य सङ्गरे निजस्य तेजशिखिनः परशताः वितेनुरङ्गारमिवा यशः परे महाराजः नलः यदा युद्धार्थं गच्छति स्म तदानीम् अनेकान् शत्रून् मारितवान् स्वकीयं तेजः आसीत् इत्युक्ते किं प्रतापः प्रतापः एव वह्निः यदा वह्निः ज्वलन् भवति तदुपरि जलं स्थापयामः चेत् किं भवति किम् अवशिष्यते वह्निः तु नश्यति पुनः किम् अवशिष्यते भस्म न भस्म सर्वमपि दग्धं चेत् भस्म अवशिष्यते मध्ये एव जलं स्थापयामः चेत् तस्य अंगार इत्युच्यते काष्ठं काष्ठं पूर्वतन स्थिति केण्डन इद्दिलु तदवशिष्यते अत्रापि तथैव अभवत् स्फुरद्धनुर्निस्वनतद् घनाशुगा धनुः अस्ति खलु धनुः गृहीत्वा टङ्कारं करोति धनुः एव मेघ इव तस्य टङ्कारः गर्जितम् इव मेघगर्जनम् इव यदा मेघगर्जनं भवति तथा वृष्टिः भवेत् धनुष्तः का वृष्टिः भवति
बाणानां वृष्टिः। इदानीं धनुः एव मेघः, धनुषः टङ्कारः गर्जनं, तदनन्तरं बाणाः एव वृष्टिः। एकं बाणं न प्रयुङ्क्ते, बहून् बाणान् प्रयुङ्क्ते खलु, अतः तद् वृष्टिः। तत्र नलस्य तेजः अस्ति। प्रगल्भवृष्टिव्ययितस्य इत्युक्ते ते शत्रूणां, नलस्य तेजः इति न, शत्रूणां तेजः अस्ति, तदुपरि बाणवृष्टिः अभवत्, नलबाणवृष्टिः। निजस्य स्वस्य तेजशिखिनः परे, परे इत्युक्ते शत्रवः, परश्शताः अंगारम् इव अयशः किं वितेनुः, वितेनुः इत्युक्ते विस्तारितवन्तः। कस्य विस्तारः जातः? अयशसः विस्तारः जातः। अयशसः वर्णः कः? कृष्णवर्णः इति उक्तम्। यदा बाणाः तेषाम् उपरि पतिताः, तेषां का कथा जाता? तेषां का कथा जाता बाणपातेन? ते तु मृताः, ते कृष्णवर्णीयाः न जाताः। तथापि इदानीं बाणवृष्ट्या अंगारः इव जाताः इति वर्णनीयं कविना। अन्यत् सर्वं बहु सम्यक् अस्ति। धनुः मेघः इव सम्यक् अस्ति, धनुषः टङ्कारः गर्जनमिव तदपि बहु सम्यक् अस्ति, बाणाः वृष्टिरिव तत् सम्यक् अस्ति। वृष्टिः यत्र पतति तत्र अंगार उत्पत्तिः भवेत् किल, तद् न जातम्। अतः कवि समयम् आनयति। तेषाम् अयशः तत्र अस्ति। अयशसः वर्णः कः? कृष्णवर्णः, देव अंगारा। इदानीं साधारणधर्मः आगतः सर्वविषयेषु इति सुन्दरः श्लोकः अभवत्। नो चेत् एतत् सर्वं सम्यक् अस्ति, अत्र अंगारः अस्ति, अत्र शवाः सन्ति, अंगारस्य शवस्य च कः सम्बन्धः इति वक्तव्यं। न कृष्णवर्णीयसम्बन्धः अस्ति, अयशः अंगारो नाम इति वयं वक्तुं शक्नुमः। एतद् अहमेव पाठयामि, किञ्चित् कठिनमस्ति अतः। स्फुरद्धनुर्निस्वन तद्घनाशुग प्रगल्भवृष्टिव्ययितस्य संगरे निजस्य तेजश्शिखिनः परश्शता वितेनुरङ्गारमिवायशः परे। पुनः पठितुं शक्यते वा? पश्यतु। अग्रे एतावत्पर्यन्तं वीररसः आसीत्, किञ्चित् शृङ्गाररसं प्रति आगच्छामः। रक्तस्त्वं नवपल्लवैरहमपि श्लाघ्यैः प्रियाया गुणैः त्वामायान्ति शिलीमुखाः स्मरधनुर्मुक्ताः सखे मामपि कान्तापादतलाहतिस्तव मुदे तद्वन्ममाप्यावयोः सर्वं तुल्यमशोक केवलमहम् धात्रा सशोकः कृतः। अत्र कश्चन विरही अशोकवृक्षं वदति। ध्वन्यालोके एतत् पद्यमस्ति, ये पठितवन्तः ते जानन्ति। अशोकवृक्षं कथयति, अहं भवानपि समानः। सर्वत्र कविसमयम् आश्रयति तदर्थम्। त्वं रक्तः कैः नवपल्लवैः, पल्लवानां वर्णाः रक्तवर्णः भवति। पल्लवः नाम न विकसितं पुष्पं, न पर्णं, नूतनपर्णम्, अंकुरः इत्युच्यते। नवपल्लवैः त्वं रक्तः, भवतः वर्णः रक्तः, मम वर्णः अपि रक्तः। किमर्थं? श्लाघ्यैः प्रियाया गुणैः। तस्मिन् रागः अस्ति खलु। रक्तवर्णः कस्य कस्य इति उक्तं पूर्वम्? अत्र अस्ति खलु। कुत्र अस्ति? बहु पृष्ठतः अस्ति। अस्तु, पुनः अग्रे एव गच्छामः, तस्य दर्शनस्य आवश्यकता नास्ति। क्रोधरागयोः रक्तत्वं।
अतः सः वदति अहमपि रक्तः, यतोहि मयि रागः अस्ति, अथवा अहं प्रियायाम् अनुरक्तः अस्मि, एवं रक्तः। अहं प्रियायाः गुणैः रक्तः, त्वं केन कैः रक्तः? नवपल्लवैः रक्तः। पुनः त्वामायान्ति शिलीमुखाः, अत्र कविसमयः कोऽपि नास्ति, तथापि अर्थः सुन्दरः अस्ति। अस्ति कविसमयः, एकस्मिन् अर्थे अस्ति। त्वां शिलीमुखाः आयान्ति, शिलीमुखाः नाम अर्थद्वयमस्ति। अशोकवृक्षं के शिलीमुखाः आयान्ति? भ्रमराः। एतदपि स्मरन्तु सर्वदापि, शिलीमुखशब्दस्य अर्थद्वयम्, एकं तु भ्रमरः इति, द्वितीय अर्थः बाणः इति। भ्रमरः बाणः इति। त्वां शिलीमुखाः आयान्ति, अशोकवृक्षं भ्रमराः आगच्छन्ति सहजतया, यत्र पुष्पाणि सन्ति तत्र। विरहिणं कुत्र शिलीमुखाः आगच्छन्ति? भ्रमराः तु नागच्छन्ति, परन्तु बाणाः आगच्छन्ति। कीदृशबाणाः? स्मरधनुर्मुक्ता सखे मामपि। स्मरः मन्मथः अस्ति, सः यान् बाणान् प्रयुङ्क्ते ते बाणाः मामायान्ति। पुनः एकमस्ति, अशोकः कथं विकसति इति उक्तम्? स्त्रीणां पादाघाताद् अशोकः विकसति। अतः वदति कान्तापादतलाहतिस्तव मुदे। कान्तायाः स्त्रियः पादतलेन आहतिः, ताडनं, तव मुदे, ममापि मुदे, कान्ता पादतलाहतिः। तस्य कथं प्रियं? स्वकीयप्रियायाः पादेन ताडनं प्राप्नुयाम् इति सः इच्छति, अतः तदपि समानम्। एकत्र तु कविसमयः। अस्तु, एवं सर्वं तुल्यमशोक केवलमहं धात्रा सशोकः कृतः इति वदति। सर्वं तुल्यं। किं सर्वं तुल्यम्? अहमपि रक्तः, त्वमपि रक्तः, शिलीमुखाः त्वामायान्ति, मामपि आयान्ति। शिलीमुखाः इत्येव वक्तव्यमत्र। बाणाः इत्युक्ते अशोकवृक्षं कुत्र बाणाः आयान्ति इति प्रश्नः भवति। अतः त्वां शिलीमुखाः आयान्ति, मामपि शिलीमुखाः। तृतीयं किं? कान्तापादहतिः इति अंशः भवतः प्रियः भवति, ममापि प्रियः भवति। सर्वं तुल्यं, परन्तु भवान् अशोकः अस्ति। अशोकः इत्युक्ते शोकरहितः इति। अहं सशोकः, शोकसहितः अस्मि, धात्रा सशोकः कृतः इति। अन्यस्मिन् समये एषः उदाहरणरूपेण एतत् पद्यम् उल्लिखितं, परन्तु अत्र कविसमयाः कति सन्ति पश्यतु। के के कविसमयाः सन्ति एकवारं चिन्तयामः। पल्लव कविसमयः न, सामान्यविषये। रागस्य रक्तत्वम् उत्तमम्, एकम्। द्वितीयपादेपि अस्ति, तत्तु तृतीयपादे अस्ति। द्वितीयपादे तद् कविसमयत्वेन कथं तत्र उक्तमस्ति खलु, किमस्ति? एतावत् पठितवन्तः। मौर्वीरोलम्बमाला धनुरथविशिखा कौसुमा पुष्पकेतोः भिन्नं स्यादस्य बाणैः युवजनहृदयं। स्त्रीटग स्मरः कुत्र बाणान् प्रयुङ्क्ते? स्त्रीषु न, विरहिषु बाणान् प्रयुङ्क्ते इति अस्ति। तद्वितीयः कविसमयः। तृतीयपादेपि कविसमयः अस्ति। कः? पादाघाताद् अशोको विकसति इति तृतीयोऽपि कविसमयः। एवं कविसमयत्रयमस्ति। भवतु, एवं कविसमयत्रयम् अत्र अस्ति। ज्ञातम्? एकवारं श्लोकं पठन्तु तर्हि। अहम् आरम्भं करोमि। रक्तस्त्वं नवपल्लवैः
अत्र एकः श्लोकः अस्ति, प्रसिद्धः श्लोकः, पाठयामि, अनुवदतु। स्निग्धश्यामलकान्तिलिप्तवियतो वेल्लद्वलाकाघनाः वाताशीकरिणः पयोदसुहृदाः सुहृदाम् आनन्दकेकाः कलाः कामं सन्तु दृढं कठोरहृदयो रामोऽस्मि सर्वं सहे वैदेही तु कथं भविष्यति हः हा देवी धीरा भव। कथं भविष्यति पुनः इत्यपि पाठान्तरमस्ति। अत्र रामः वदति वृष्टिकाले, सीताविरहे अस्ति, पठितवन्तः वा एतं श्लोकम्? तर्हि अर्थं न कथयामि, कविसमयः कुत्र अस्ति इति वदन्तु। स्निग्धश्यामलकान्तिलिप्तवियतः, आकाशे मेघाः सन्ति, घनाः इति उक्तम्। अनन्तरं वाताः शीकरिणः, शीतलवाताः सन्ति। पयोदसुहृदाम् आनन्दकेकाः कला, पयोदसुहृदा नाम के अत्र? पयोद इत्युक्ते मेघः, पयोदसुहृदः उक्तम्। चातकः न, अत्र मयूरः, चातकः अपि पयोदसुहृदः, सम्यक्, मयूरः। परन्तु अत्र मयूराणाम् आनन्दकेकाः कलाः सन्ति। कामं सन्तु दृढं कठोरहृदयो रामोऽस्मि सर्वं सहे। अहं रामः अस्मि, एतादृशविरहोत्तेजकवस्तूनि सन्ति चेदपि अहं रामः अस्मि इति कारणेन सहे। परन्तु वैदेही सीता तु बहु कोमला, सा कथं सहते, अतः हा देवी धीरा भव इति वदति। बहु शीघ्रम् उक्तवान्। इदानीं भवद्भिरपि शीघ्रं कविसमयः कुत्र अस्ति इति वक्तव्यम्। तत्र अन्यत् सम्पूर्णं पठतु, ज्ञायते। अन्ते न श्रुतं मया, सम्यक् स्यात् इति चिन्तयामि। पुनः वदतु। वृष्टिकाले एव मयूरः नृत्यति इति अस्ति खलु। पयोदसुहृदाम् आनन्दकेकाः कलाः इति। बहु स्फुटतया अत्र कविसमयः नास्ति, तथापि कविसमयः अस्ति इति वक्तुं शक्यते। भवन्तः किम् अवगतवन्तः? अस्तु, अग्रे गच्छामः। अत्र अस्ति, रामः उत्तररामचरिते एवं रोदनं करोति। हा हा देवी स्फुटति हृदयं ध्वंसते देहबन्धः शून्यं मन्ये जगदविरतज्ज्वालमन्तर्ज्वलामि सीदन्नन्धे तमसि विधुरो मज्जतीवान्तरात्मा विश्वं मोहस्थगयति कथं मन्दभाग्यः करोमि। एतत् पठितं खलु भवद्भिः उत्तररामचरितं? नास्ति वा इदानीं? नास्ति। अस्तु, अत्र किं पादद्वयमेव पश्यामः, तत्रैव कविसमयः अस्ति। हा हा देवी स्फुटति हृदयं, हृदयं स्फुटति, देहबन्धः ध्वंसते इत्युक्ते देहः अपि दृढः नास्ति, जगत् सर्वमपि शून्यं मन्ये, अविरलज्वालम् अन्तः ज्वलामि, मम बहु विरहज्वाला देहे अस्ति इति रामः वदति। अत्र कुत्र अस्ति कविसमयः? स्फुटति हृदयम् इत्यत्र अस्ति। किं विप्रलम्भस्य तापैः हृदयं स्फुटति इति उक्तं खलु, तत्र अस्ति इति। भवतु, ज्ञातं खलु? एकवारं पुनः श्लोकं पठतु। हा हा देवी एकमन्तिमं पश्यामः। रक्ताशोकश्चलकिसलयः केसरश्चात्र कान्तः प्रत्यासन्नौ कुरबकवृतेः माधवी मण्टपस्य एकः सख्यास्तव सह मया वामपादाभिलाषी काङ्क्षत्यन्यो वदनमदिरां दोहदच्छद्मनास्याः।
अत्र द्वौ वृक्षौ स्तः रक्ताशोकः चलकिसलयः रक्ताशोकः अन्यः केसरः केसरः इत्युक्ते बकुलः एव बकुलस्य नामान्तरं केसरः इति इदानीं सर्वम् अवगतं भवद्भिः रक्ताशोकस्य किम् आवश्यकं पुष्पं विकसेत् चेत् अशोकस्य पादाघातः अनन्तरं केसरस्य बकुलस्य तदेव एवं प्रत्यासन्नौ तत्रैव समीपे आवाम् आगतवत्यौ इति काचित् नायिका वदति तत्र एकः वृक्षः किम् इच्छति एकः सख्यास्तव सह मया भवत्याः मम च वामपादाभिलाषी वामपादेन ताडनम् इच्छति काङ्क्षत्यन्यो वदनमदिराम् अन्यः वृक्षः तन्नाम केसरवृक्षः वदनमदिरां काङ्क्षति दोहदच्छद्मनास्य दोहदच्छद्म एतादृशं कर्म यदस्ति किम् अशोके पादताडनम् अथवा बकुले निष्ठीवनम् इत्येतत् सर्वं दोहदम् इत्युच्यते दोहदम् इति अतः दोहदच्छद्मन अस्याः किम् एतद् वाञ्छति अतः एतद् अस्माभिः करणीयम् इति अत्र कुत्र अस्ति कविसमयः पादाघातात् अशोकः विकसति इति एकः कविसमयः द्वितीयः कविसमयः मध्यनिष्ठीवनात् बकुलः विकसति इत्येवं कविसमयः अस्ति एकवारं पठामः रक्ताशोकश्चलकिसलयः उत्तमम् एकम् अंशं दृष्ट्वा समापयामः एतत् सर्वं पद्यानि अभवन् कुत्रचित् नाटकेषु समग्रकथा एव तथा अत्र मालती माधवे दोहद मालविकाग्निमित्रे दोहदप्रसङ्गः अस्ति कथा भिन्ना अस्ति मालती माधवस्य बहु दीर्घा अस्ति परन्तु अत्र दोहदप्रसङ्गः नाम इदानीं यदुक्तम् अशोकः विकसति इति तद् मालविका अलङ्कृतेन पादेन अशोकवृक्षस्य दोहदं कुर्यात् यदि पञ्चमे दिने अशोकवृक्षः फुल्लितः न भवति तर्हि मालविकायै दण्डः दीयते यदि फुल्लितः भवति तर्हि मालविका यद् इच्छति तस्य दानं राज्ञा क्रियते इति आदेशः कृतः एवं मालविकया दोहदे कृते अशोकवृक्षः फुल्लितः इत्येषः दोहदप्रसङ्गस्य सारभूतः अंशः यदा मालविकाग्निमित्रं पठन्ति तदानीं समयः एषः प्रसङ्गः ज्ञायते तस्य राज्ञी या अस्ति सा मालविकां न इच्छति परन्तु मालविका राजानम् इच्छति अतः भवती दोहदक्रियां करोतु यदि अशोकवृक्षः फुल्लितः भवति यदि इच्छति भवती तदहं दास्यामि इति वदति तदनन्तरं दोहदः भवति मालविका दोहदं करोति अशोकवृक्षः विकसति इति कथा तत्र वर्णिता तद् भवन्तः पश्यन्तु इदानीं गृहकार्यम् अत्र मया 8 श्लोकाः दर्शिताः तद् भवतां हस्तेपि आगच्छेयुः अथवा इदानीं फोटो अपि बहवः स्वीकृतवन्तः 8 श्लोकेषु एवं 5 श्लोकाः भवद्भिः चेतव्याः तस्य तात्पर्यं लेखनीयं कविसमयः कुत्र अस्ति इत्यपि लेखनीयम् 8 श्लोकाः सन्ति तेषु 5 एव श्लोकाः स्वीकरणीयाः तस्य लेखनीयम् अन्य नूतनश्लोकाः लिखन्ति चेदपि चिन्ता नास्ति परन्तु एतेषु 5 श्लोकाः अवश्यं भवेयुः 5 श्लोकानां तात्पर्यं पुनः कविसमयः कुत्र कः कविसमयः इति लेखनीयं श्वः भवतु वा अस्तु तर्हि अधुना धन्यवादाः अधुना भोजनविरामः अतः 2 सर्वैः समयेन अत्र भाव्यम्